अथ प्रथमाष्टके द्वितीयप्रश्नः प्रारम्भः। ॐ उद्धन्यमानभस्या अभेद्यम् अपपाप्मानं गजबानस्य हन्तु शिवानः सन्तु प्रतिशश्चतस्रः शन्नो माता पृथिवीतोकसाता शन्नो देवीरभिष्टगे आपो भवन्तु पीतगे शङ्ग्योरभिस्रवन्तु नः वैश्वानरस्य रूपं पृथिव्यां परिस्रसा स्यो नमाविशन्तु नः यदिदं दिवगततः पृथिव्याः सञ्जज्ञाने रोदसी सम्बभूवतुः ऊषाहन् कृष्णमवत् कृष्णमूषाः इहोभयोर्यज्ञिजपाकपिष्ठाः ऊतैः कुर्वाणो यत्पृथिवीमचरः गुहाकारपाखुरूपं प्रतीत्य तत्तेऽन्यक्तमिह सम्भरन्तः शतञ्जीवेम शरदः सवीराः ऊर्जं पृथिव्या रसभाभरन्तः शतञ्जीवेम शरदः पुरूचीः वम्रीभिरनुवित्तं गुहासु श्रोत्रन्त उर्व्यपधिरा भवामः प्रजापतिसृष्टानां प्रजानां क्षुधोपहत्यै सुवितन्नो अस्तु उपप्रभिन्नविषमूर्जं प्रजाभ्यः सूदं गृहेभ्यो रसभाभरामि यस्य रूपं बिभ्रति वामविन्दत् गुहा प्रविष्टा गुंसरिरस्य मध्ये तस्येदं विहतमाभरन्तः अचम्बट्कारभस्यां विधेम यत्पर्यपश्यत्सरिरस्य मध्ये उर्वीमपश्यज्जगतः प्रतिष्ठाम् तत्पुष्करस्यागतनाद्धिजातं पर्णं पृथिव्याः प्रथनगुं हरामि याभिरदृगुं हज्जगतः प्रतिष्ठाम् उर्वीमिमां विश्वजनस्य भर्त्रीं तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतपवृतं प्रजासु तत्सम्भरन्नुत्तरतो निधाय अतिप्रगच्छन्दुरितिन्तरेयम् अश्वो रूपं कृत्वा गतश्वत्थे तिष्ठः संवत्सरं देवेभ्यो निलाय तत्तेऽन्यक्तमिह सम्भरन्तः शतञ्जीवेम शरदस्तवीराः ऊर्जः पृथिव्या अध्युत्थितोऽसि वनस्पते शतवलुषो विरोह त्वया वयमिषमूर्जं मदन्तः रागस्पोषे रसभिषामदेव गायत्र्याः क्रियमाणस्य गत्तेः पर्णमपतत्तृतीगस्यै दिवोधि सोऽयं पर्णस्तोमपर्णाद्धिजातः ततो हरामि सोमपीठस्यावरुध्यै देवानां ब्रह्मपादं वदतां यत् उपाशृणोः शुश्रवा वै श्रुतोऽसि ततो माविशतु ब्रह्मवर्चसं तत्सम्भरग्स्तदवरुन्धीग साक्षात् यगाते सृष्टस्याग्नेः हेतिमशमगत्प्रजापतिः ताभिवामप्रदाहाय शमीगुं शान्त्यै हराम्यहम् यत्ते सृष्टस्य गतः विकङ्कतम्भा आर्च्छज्जातवेदः त्यगाभासा संमितः उरुन्नो लोकमनुप्रभाहि यत्ते तान्तस्य हृदयवाच्छिन्दन् जातवेदः मरुतोद्भिस्तमयित्वा एतत्ते तदशनेः सम्भरामि सात्मा अग्ने सहृदयो भवेह चित्रिकादश्वत्थात् संहृता बृहत्यः शरीरमभिसग्धस्कृतास्थ प्रजापतिराजज्ञमुखेन संहिताः तिस्रस्त्रिवृद्भिर्मिथुनाः प्रजाहात्यै अश्वत्थाद्धव्यवाहाद्धिजाताम् अग्नेस्तनून्यग्नियागुं संभरामि शान्तयो निगुंशमी गर्भम् अग्नये प्रजनयितवे यो अश्वत्थः शमी गर्भः आरुरोहत्वे स च तन्ते हरा बिब्रह्मरा यज्ञियैः केतुभिः सह यन्त्वा समभरञ्जातवेदः यथा शरीरं भूतेषु न्यक्तं स सम्भृतस्तेदशिवः प्रजाभ्यः उरुन्नो लोकमनुनेषि विद्वान् प्रवेधसे कवये मेध्याय वचो वन्दारुवृषभागवृष्णे यतो भगमभगन्तन्नो अस्तु अवदेवान् यजेहेड्यान् समिधाग्निन्दुभस्यत घृतैर्बोधयता तिथिम् आस्पिन् हव्याजुहोतन उपत्वाग्ने हविष्मतीः घृताचीर्यन्तु हर्यत जुषस्व समिधो बमा तन्ता समिद्भिरङ्गिरः घृतेन वर्धयामसि बृहच्छोचागविष्ट्या
समिध्यमानः प्रथमोऽनु धर्मः समक्तुभिरज्यते विश्ववारः शोचिष्केशो घृतनिर्निक्पावकः सुयज्ञो अग्निर्गजथाग देवान् घृतप्रतीको घृतयो निरग्निः घृतैः समिद्धो घृतमस्यान्नम् घृतपृषस्त्वा सरितो वहन्ति घृतं पिबन् सुगजा यक्षिदेवान् आयुर्दा अग्ने हविषो जुषानः घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यम् पितेव पुत्रमभिरक्षतादिमम् त्वामग्ने समिधानिञ्यविष्ठ देवादूतं चक्रिरे हव्यवाहम् उरुज्जृगसङ्घृतयो निमाहुतम् त्वेषं चक्षुर्दधिरे चोदयन्वति त्वामग्ने प्रतिव आहुतं घृतेन सुम्नागवस्तु शबिधा समीधिरे सवावृधान ओषधीभिरुक्षितः उरुज्जृगागुंसि पार्थिवा वितिष्ठसे घृतप्रतीकं वरुतस्य धूरुषदम् अग्निं मित्रन्न सबिधा न रुञ्जते इन्धानो अक्रो विदथेषु तीद्यते शुक्रवर्णामुदुनो जगुंसते धियम् प्रजा अग्ने संवासय आशाश्च पशुभिः सह राष्ट्राण्यस्मा आधेहि यान्यासन् सवितुः सवे मही विश्वद्नी सतटे हृतस्य अर्वाची एतन्धरुणे रहीना अन्तर्वत्नी जन्यञ्जातवेदसम् अध्वरानाञ्जनगथः पुरोगाम् आरोहतं दशतगुं शक्वरीर्मम ऋतेनाग्न आगुषा वर्चसा सह जोग्जीवन्त उत्तरामुत्तरागुं सभाम् दर्शमहं पूर्णमासं यज्ञं यथा गजै ऋत्वियवती स्थो अग्निरेतसौ गर्भं दधाथान्ते वा महं ददे तत्सत्यं यद्वीरं बिभृतः वीरं जनगिष्यथः ते मत्प्रातः प्रजनिष्येथे ते मा प्रदाचे प्रजनगिष्यथः प्रजगा पशुभिर्ब्रह्मवर्चसेन सुवर्गे लोके अनृतात् सत्यमुपैमि मानुषाद्दैव्यमुपैमि दैवीं वाचिं गच्छामि शल्कैरग्निमिन्धानः उभौ लोकौ सनेमहम् उभयोर्लोकयोरुद्ध्वा अतिमृत्युन्तराम्यहम् जातवेदो भुवनस्य रेतः इह सिञ्च तपसो यज्जनिष्यते अग्निमश्वत्थादधि हव्यवाहम् शमीगर्भाज्जनगणयो मयो भूः अयन्ते योनिरृत्वियः यतो जातो अरोचथाः तञ्जानन्नग्न आरोह अथानो वर्धगारगिम् अपेतवीतविच सर्पतातः येत्रस्थपुरानागे च नूतनाः अदादिदं यमोपसानं पृथिव्याः अक्रण्डिबं पितरो लोकमस्मै अग्नेर्भस्मास्यग्नेः पुरीशमसि संज्ञानमसि कामधरणं मयि ते कामधरणं भूयात् संवत्सृजामि हृदगानि सकुं सृष्टं मनो अस्तु वः सकुं सृष्टः प्राणो अस्तु वः संज्ञावः प्रियास्तनुवः सम्प्रिया हृदगानि वः आत्मा वो अस्तु सम्प्रियः सम्प्रियास्तनुवो बवा कल्पेतान् द्यावा पृथिवी कल्पन्तामाप ओषधीः कल्पन्तामग्नयः पृथक् मम ज्येष्ठ्यागसव्रताः येऽग्नयः समनसः अन्तराद्यावा पृथिवी वासन्तिका वृतो अभिकल्पमानाः इन्द्रमिव देवा अभिसंविशन्तु दिवस्त्वा वीर्येण पृथिव्यै महिम्ना अन्तरिक्षस्य पोषेण सर्वपशुपादधे अजीजनन्नमृतं मर्त्यासः अस्रेमानन्तरणिं वीडुजम्भं दशस्वसारो अग्रुवः समीचीः पुमागुं सञ्जातमभिसकुं प्रभन्ताम् प्रजापतेस्त्वा प्राणेनाभिप्राणिमि पूष्णः पोषेण मह्यम् दीर्घायुत्वाकशतशारदाय शतगुं शरद्भ्य आकुशे वर्चसे जीवात्वयि पुण्याय अहं त्वदस्मि मदसि त्वमेतत् ममासि योनिस्तव योनिरस्मि ममेव सन्वह हव्यान्यग्ने पुत्रः पित्रे लोकगर्जातवेदः प्राणे त्वामृतमादधामि अन्नादमन्नाद्याय गोप्तारङ्गुप्त्यै सुगार्हपत्यो विदहन्नरातीः उषसः श्रेयसीर्दधते अग्ने सपत्नाकुम् अपबाधपानः
रागस्पोषमिषमूर्जभस्मासु धेहि इमा उमामुपतिष्ठन्तु राजः आभिः प्रजाभिरिह संवसेय इहो इडा तिष्ठतु विश्वरूपी मध्ये वसोर्दीतिः जातवेदः ओजसे बलागत्वोद्यच्छे वृषणे शुष्मायागुषे वर्चसे सपत्नतूरसि वृत्रतुः यस्ते देवेषु बहिपासु वर्गः यस्त आत्मा पशुषु प्रविष्टः पुष्टिर्याते मनुष्येषु पप्रथे तया नो अग्ने जुषपान एहि दिवः पृथिव्याः पर्यन्तरिक्षात् वाताहात् पशुभ्यो अध्योषधीभ्यः यत्र यत्र जातवेदस्तं बभूथ ततो नो अग्ने जुषपान एहि प्राचीमनुप्रतिशम्रेहि विद्वान् अग्नेरग्ने पुरो अग्निर्भवेह विश्वा आशादीद्यानो विभाहि ऊर्जन्नो धेहि द्विपदे चतुष्पदे अन्वग्निरुषसामग्रपक्ष्यते अन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मीन् अनुद्यावा पृथिवी आततान विक्रमस्व महागुम् असीं वेदिषन्मानुषेभ्यः त्रिषु लोकेषु चागृहि यदिदं दिवो यदधः पृथिव्याः संविधाने रोदसी सम्बभूवतुः तयोः पृष्ठे सीदतु जातवेदाः शम्भुः प्रजाभ्यस्तनुवेस्यो नः प्राणन्त्वामृत आदधामि अन्नादमन्नाद्याय गोप्तारङ्गुप्त्यै यत्ते शुक्रशुक्रं वर्चः शुक्रातनुः शुक्रं ज्योतिरजस्रं तेन मेदीतिः तेन त्वादधे अग्निनाहाग्ने ब्रह्मणा आनशे व्यानशे सर्वपागुर्व्यानशे नर्यप्रजां मे गोपाय अमृतत्वाय जीवसे जाताञ्जनिष्यमानाञ्च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय रथमन्नभिहायुषे अदब्धायोषीततनो अविषन्नः पितुं कृणु शग्गस्य पशून्मे गोपाय द्विपादो ये चतुष्पदः अष्टाशफाश्च य इहाग्ने ये चैकशफा आशुगाः सप्रतसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमाजुरुपासताम् अहे बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः ऋचस्तावानि यजोगुंषि सा हि श्रीरमृता सताम् चतुःशिखण्डागुवतिः स्तुपेशाः घृतप्रतीका भुवनस्य मध्ये मर्मृज्यमाना महते सौभगाय मह्यन्धुक्ष्मगजपानाय काभान् इहैव सन्तत्र सतो वो अग्नयः प्राणेन वाचा मनसापि भर्मि तिरोमासन्तमायुर्मा प्रहासीत् ज्योतिषा वो वैश्वानरेणोपतिष्ठे पञ्चधाग्नीन्यक्रामत् विराट् सृष्टा प्रजापतेः ऊर्ध्वारोहद्रोहिणी योनिरग्नेः प्रतिष्ठितिः न वैतान्यहानि भवन्ति न भवैषु वर्गालोकाः यदेतान्यहान्युपगन्ति नवस्वेव तत्सु वर्गेषु लोकेषु सत्रिनः प्रतितिष्ठन्तोऽयन्ति अग्निष्टोमाः परः सामानः कार्यागित्याहुः अग्निष्टोमसंहितस्तु वर्गो लोक इति द्वादशाग्निष्टोमस्य स्तोत्राणि द्वादशमासाः संवत्सरः तत्तन्न सूक्ष्यम् उक्त्या एव सप्तदशाः परस्तामानः कार्याः पशवो वा उक्तानि पशूनामवरुध्यै विश्वजितभिजितावग्निष्टोमौ उक्त्याः सप्तदशाः परस्तामानः ते सग्गुस्तुता विराजमभिसम्पद्यन्ते वे चर्चावतिरिच्येते एकया गौरतिरिक्तः एकयायुरूणः सुवर्गो वै लोको ज्योतिः ऊर्ग्विराट् सुवर्गमेव तेन लोकमभिजयन्ति यत्परगुम्राथन्तरम् तत्प्रथमेऽहङ्कार्यम् बृहद्वितीये वैरूपं तृतीये वैराजं चतुर्थे शाक्वरं पञ्चमे रैवतगुं षष्ठे तदु पृष्ठेभ्यो नगन्ति सन्तनय एते ग्रहा गृह्यन्ते अतिग्राह्याः परस्तामसु इमानेवैतैर्लोकान् सन्तन्वन्ति मिथुना एते ग्रहा गृह्यन्ते अतिग्राह्याः परस्तामसु
मिथुनमेव तैर्यजपाना अवरुन्धते बृहत्पृष्ठं भवति बृहद्वै सुवर्गो लोकः बृहतैव सुवर्गं लोकं यन्ति त्रयस्त्रिगुंशिताभसापा माध्यन्दिने पवपाने भवति त्रयस्त्रिगुंशद्वै देवताः देवता एवावरुन्धते एवागितः पराञ्चकुं संवत्सरमुपयन्ति न हैनं ते स्वस्ति समश्नुवते अथ ये बुतोर्वाञ्चमुपयन्ति ते हैनग्स्वस्ति समश्नुवते एतद्वा अमुतोर्वाञ्चमुपयन्ति यदेवं यो ह खलु वाव प्रजापतिः स उवेवेन्द्रः ततु देवेभ्यो नयन्ति सन्ततिर्वा एते ग्रहाः यत्परः सामानः विशुवान् दिवाकीर्त्यम् यथा शालाकै पक्षसि एवकं संवत्सरस्य पक्षसि यदेतेन गृह्येरन् विशूची संवत्सरस्य पक्षसि व्यवस्रकुं सेयाताम् आर्तिमार्च्छयुः यदेते गृह्यन्ते यथा शालाकै पक्षसि मध्यमं भगुंशमभिसमागच्छति एवकं संवत्सरस्य पक्षसि दिवाकीर्त्यमभिसन्तन्वन्ति नार्तिमार्च्छन्ति एकविगुंशमहर्भवति शुक्राग्राग्रहा गृह्यन्ते प्रत्युत्तभ्यै स गत्वाग सौर्य एततः पशुरालभ्यते सौर्योतिग्राह्यो गृह्यते हरेव रूपेण समर्थयन्ति अथो अन्न एवैष बलिर्क्रियते सप्तैतदहरतिग्राह्या गृह्यन्ते सप्त वै शीर्षण्याः प्राणाः असावादित्यः शिरः प्रजानाम् शीर्षन्नेव प्रजानां प्राणां दधाति तस्मात् सप्त शीर्षन् प्राणाः इन्द्रो वृत्रकुं हत्वा असुरान् पराभाव्य स इमान् लोकानभ्यजिगते तस्यासौ लोको नभिजित आसीत् तं विश्वकर्मा भूत्वाभ्यजगते यद्वैश्वकर्मणो गृह्यते सुवर्गस्य लोकस्याभिजित्यै प्रवा एतेऽस्माल्लोकाच्यवन्ते ये वैश्वकर्मणं गृह्णते आदित्यश्वो गृह्यते इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति अन्योन्यो गृह्येते विश्वान्येवान्येन कर्माणि कुर्वाणायन्ति अस्यामन्येन प्रतितिष्ठन्ति तावापरार्धात् संवत्सरस्यान्योन्यो गृह्येते तावुभौ सह महाव्रते गृह्येते यज्ञस्यैवान्तं गत्वा उभयोर्लोकयोः प्रतितिष्ठन्ति अर्क्यमुक्तं भवति अन्नाद्यस्यावरुद्ध्यै एकविगुंश एष भवति एतेन वै देवा एकविगुंशेन आदित्यमित उत्तमगुं सवर्गं लोकमारोहयन् स वा एष इत एकविगुंशः तस्य दशावस्तादहानि दश परस्तात् स वा एष विराज्युभगतः प्रतिष्ठितः विराजिः वा एष उभगतः प्रतिष्ठितः तस्मादन्तरेमौ लोकौ यन् सर्वेषु सुवर्गेषु लोकेष्वभितपन्नेति देवा वा आदित्यस्य सुवर्गस्य लोकस्य पराचोदिपादादभिभयुः तच्छन्दोभिरदृगुं हन्धृत्यै देवा वा आदित्यस्य सुवर्गस्य लोकस्य अवाचोपपादादभिभयुः तं पञ्चभिरश्मिभिरुदवगन् तस्मादेकविगुंशे हन्पञ्च दिवाकीर्त्यानि क्रियन्ते रश्मयो वै दिवाकीर्त्यानि ये गायत्रे ते गायत्रीषूत्तरयोः पवपानयोः महादिवाकीर्त्यगुंहोतः पृष्ठम् विकर्णम् ब्रह्मसामम् भासोऽग्निष्टोपः अथैतानि पराणि परैर्वै देवा आदित्यगुं सुवर्गम् लोकमपारयन् यदपारयन् तत्पराणाम् परत्वम् पारयन्त्येनम् पराणि य एवम् वेद अथैतादिस्पराणि स्परैर्वै देवा आदित्यगुं सुवर्गम् लोकमस्पारयन् यदस्पारयन् तत्स्परानागस्परत्वम् स्पारयन्त्येनग्गस्पराणि य एवम् वेद अप्रतिष्ठां वा एते गच्छन्ति एषाकुं संवत्सरेणाप्तेथ एकादशिन्याप्यते वैष्णवं वामनमालभन्ते यज्ञो वै विष्णुः यज्ञमेवालभन्ते प्रतिष्ठित्यै ऐन्द्राग्नमालभन्ते इन्द्राग्नी वै देवानामगाजगामानौ ये एव देवते अजातयाम्नि
ते एवालभन्ते वैश्वदेवमालभन्ते देवता एवावरुन्धते द्यावा पृथिव्यान्धेनुमालभन्ते द्यावा पृथिव्योरेव प्रतितिष्ठन्ति वायव्यं वत्समालभन्ते वायुरेवैभ्यो यथागतनाद्देवता अवरुन्धे आदित्यामपिं वशामालभन्ते इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति मैत्रावरुणीमालभन्ते मित्रेणैव यज्ञस्य स्विष्टगुं शमगन्ति वरुणेन दुरिष्टं प्राजापत्यन्तो परं महाव्रत आलभन्ते प्राजापत्योऽतिग्राह्यो गृह्यते अहरेव रूपेण समर्थयन्ति अथो अह्न एवैष बलिः क्रियते आग्नेयमालभन्ते प्रतिप्रज्ञात्यै अजपेत्वानुवा एते पूर्वैर्मासैरवरुन्धते यदेते गव्याः पशव आलभ्यन्ते उभकेषां पशूनामवरुध्यै यदतिरिक्तामेकादशिनीमालभेरन् अप्रियं भ्रातृयमभ्यतिरिच्येत यद्वौ द्वौ पशु समस्येयुः कनीय आयुः कुर्वीरन् यदेते ब्राह्मणवन्तः पशव आलभ्यन्ते नाप्रियं भ्रातृयमभ्यतिरिच्यते न कनीय आयुः कुर्वते प्रजापतिः प्रजाः सृष्ट्वा वृत्तोषयत् तन्देवा भूतानागुं प्रसन्तेजः संहृत्य तेनैनमभिषज्यन् महानववर्तीति तन्महाव्रतस्य महाव्रतत्वं महद्व्रतमिति तन्महाव्रतस्य महाव्रतत्वं महतो व्रतमिति तन्महाव्रतस्य महाव्रतत्वं पञ्चविंशस्तोमो भवति चतुर्विंशत्यर्थमासस्तंवत्सरः यद्वा एतस्मिन् संवत्सरेऽधिप्राजायत तदन्नं पञ्चविंशमभवत् मध्यतः क्रियते मध्यतो ह्यण्डमशितं धिनोति अतो मध्यत एव प्रजानामूर्धीयते अथ यद्वा इदमन्ततः क्रियते तस्मादुदन्ते प्रजाः समेधन्ते अन्ततः क्रियते प्रजननायैव त्रिवृच्छिरो भवति त्रेधा विहितगुंहिशिरः लोभछवीरस्थि पराचास्तुवन्ति तस्मात् तत्सदृगेव न मेद्यतोऽनुमेद्यति न गृह्यतोऽनुगृह्यति पञ्चदशोऽन्यः पक्षो भवति सप्तदशोऽन्यः तस्माद्वजागस्यन्यतरमर्धमभिपर्यावर्तन्ते अन्यतरतो हि तद्गरीयः क्रियते पञ्चविंश आत्मा भवति तस्मान्मध्यतः पशवो वरिष्ठाः एकविंशं पुच्छं द्विपदासु स्तुवन्ति प्रतिष्ठित्यै सर्वेण सह स्तुवन्ति सर्वेण ह्यात्मनात्मन्वी सहोत्पतन्ति एकैकामुच्छिगुंशन्ति आत्मन्ह्यङ्गानि बद्धानि न वा एतेन सर्वः पुरुषः यदित इतो लोमानि दतो दखान् परिमादः क्रियन्ते तान्येव तेन प्रत्युप्यन्ते औदुम्बरस्तल्पो भवति ऊर्ध्वा अन्नमुदुम्बरः ऊर्ज एवान्नाद्यस्यावरुध्यै यस्य तल्पसद्यमनभिजितग्रः स्यात् स देवानागुंसां यक्षे तल्पसद्यमभिजगानीति तल्पबार्ह्योद्गायेत् तल्पसद्यमेवाभिजगति यस्य तल्पसद्यमभिजितग्रः स्यात् स देवानागुंसां यक्षे तल्पसद्यं मा पराजयेषीति तल्पबार्ह्योद्गायेत् न तल्पसद्यं पराजयते प्लेङ्खेश गुंसति महो वै प्लेङ्खः महस एवान्नाद्यस्यावरुध्यै देवासुराः संयत्ता आसन् त आदित्ये व्यागच्छन्त तन्देवाः समजयन् ब्राह्मणश्च शूद्रश्च शर्मकर्ते व्यागच्छेते दैव्यो वै वर्णो ब्राह्मणः असुर्यः शूद्रः इमे रात्सुरिवेषु भूतमक्रन्नित्यन्यतरो ब्रूयात् इम उद्वासेकारिण इमे दुर्भूतमक्रन्नित्यन्यतरः यदेवैषाकुं सुकृतं याराद्धिः तदन्यतरोऽभिश्रीणाति यदेवैषां दुष्कृतं याराद्धिः तदन्यतरोपहन्ति ब्राह्मणः सञ्जगति अमुमेवादित्यं भ्रातृव्यस्य संविन्दन्ते हरिः ओम्।